अथोच्चेद पूर्वपक्षी एवं उक्तवान् यद्धि यत्कार्यं तत् तस्मात् अविलक्षणं दृष्टम्। अयं चेतनाचेतन प्रपञ्चः ब्रह्म विलक्षणो दृश्यते, अतः ब्रह्म कारणकत्वं नास्ति। प्रधानकारणकत्वं तु वक्तुं शक्यते। तत्रापि प्रश्नः कश्चन अस्ति, प्रधानकारणकत्वं चेतने कथं भवति इति। तस्य अभिप्रायः पुरुषाधिष्ठितप्रधानं कारणम्। सर्वमेव कार्यजातं प्रधानसलक्षणमेव दृश्यते। तत्र यादवप्रकाशानुसारी कश्चित् पूर्वपक्षः मध्ये श्रुत्या जगतः ब्रह्मैव कारणकत्वं निश्चितम्। श्रुत्या ब्रह्म कारणकत्वं निश्चितं चेत् तर्हि जगतः चैतन्य अनुवृत्तिः वक्तव्या। चेतनस्य सुषुप्तिमूर्च्छादिषु चैतन्यम् अनुभूयते वा? नानुभूयते। तद्वत् घटादिषु अपि चेतनभूत ब्रह्म कारणकेषु चैतन्य अनुवृत्तिमत्सु चैतन्यं नोपलभ्यते। कुतः अयं यादवप्रकाशपक्षः इति शुक्लप्रकाशिकायां लिखितं चेत् परिणामवादः यादवप्रकाशेनैव स्वीक्रियते, स्वरूपपरिणामः। तर्हि ब्रह्मकारणकत्वं यदि भवता उच्यते, ब्रह्म तु चेतनं, तत्परिणामः जगदित्युक्तौ घटादिषु चैतन्यं नास्ति करे चैतन्यम् अनुवर्तते एव, परन्तु अनुभूतम्। एवञ्च उद्भूतचैतन्यवन्तः चेतनाः, अनुद्भूतचैतन्याश्रयाः अचेतनाः इति विभागः। तत्र खण्डनं करोति पूर्वपक्षी। पूर्वपक्षी नाम न विलक्षणत्वादिति श्रुते इति सूत्रार्थवादी। इदं सूत्रं पूर्वपक्षसूत्रम्। नित्यानुभुलब्धिः असद्भावेव साधयति, नित्यमेव नोपलभ्यते चेत् नास्ति इत्येव अर्थः। दण्डः वर्तते। तत्र चैतन्यम् अस्ति इत्युच्यते। चैतन्यकार्यं कदापि दण्डेन न दृष्टं चेत् दण्डे कथं चैतन्यं स्वीकर्तुं शक्यते? न शक्तिः वर्तते इति वदामः चेत् तदपि न। शक्तिर्नाम कदाचित् कारणान्तरसमवधाने कार्यजनकत्वं, कदाचिदपि यस्य कार्यजनकत्वं नास्ति तस्य शक्तिस्वीकारेण किं प्रयोजनम्? यस्य हि क्वचित् कदाचिदपि यत्कार्ये अनुपलब्धिः तस्य तत्कार्यशक्तिं ब्रुवाणः वन्ध्या सुतसमितिषु तज्जननीनां प्रकरणशक्तिं ब्रूताम्। वन्ध्यासुतानां समितिः तत्समितौ गत्वा भवतां जनन्यः भवत्प्रजननशक्ति मत्यः इति ब्रूताम्। ज्ञातं वा? खण्डनस्य तात्पर्यं ज्ञातं वा? तत्र कोऽर्थः? वन्ध्यायाः कदाचिदपि
जनकत्वं नास्ति तर्हि जननशक्तिः अस्ति इति कथं वक्तुं शक्यते इति तावदेव स्वीकर्तव्यम्। दृष्टान्ते बहु समन्वयः दृष्टः, शक्तिरेव नास्ति इति। अपि च वेदान्तवाक्यानि ब्रह्म जगदुपादानम् इति ब्रुवन्ति इति निश्चये सत्येव घटादीनां चैतन्यशक्तिः वक्तव्या। चेतनभूत ब्रह्मकारणकत्वं वेदान्तवाक्येन ज्ञायते इति निश्चये सति तदनुरोधेन तदुपादानके घटादौ चैतन्यशक्तिः वक्तव्या, अथवा अनुभूतचैतन्यं वा वक्तव्यम्। घटादौ चैतन्यम् अस्ति इति निश्चये सत्येव वेदान्तवाक्यानि ब्रह्मोपादानकत्ववादीनि इति निश्चेतुं शक्यते। वेदान्तवाक्यानि ब्रह्मोपादानकत्ववादीनि इति वक्तुं शक्यते अन्योन्याश्रयः। ब्रह्मोपादानकत्वनिश्चये सति ब्रह्मपरिणामभूतघटादौ चैतन्यशक्तिर्वा अनुभूतं चैतन्यं वा स्वीकर्तव्यम्। स्वरूपपरिणामपक्षे अत्र चैतन्यं वर्तते इति ज्ञायते चेत् तदनुसारेण वेदान्तवाक्यानि ब्रह्म उपादानमिति ब्रुवन्ति इति निश्चेतव्यम्। न अत्र चैतन्यं नास्त्येव घटादौ इति चेत् तर्हि विलक्षणयोः कार्यकारणभावः प्रतिपादयितुमेव न शक्यते। अपि च प्रकृतिविकारयोः कीदृशं सालक्षण्यं वर्तते इति सिद्धान्ते उच्यते। प्रकृतिर्नाम उपादान उपादेयोः कीदृशं सालक्षण्यं त्वया अभीष्टं यस्य अभावेन ब्रह्मकारणकत्वाभावः त्वया उच्यते। सर्वधर्मसारूप्यम् इष्यते वा इति चेत् तथा कार्यकारणभावेव न भवति। न हि मृत्पिण्डघटादिषु सर्वथा सारूप्यं वर्तते वा? सर्वथा सारूप्यं दृश्यते। येन केनचित् धर्मेण सारूप्यं चेत् तद् जगद्ब्रह्मणोरपि वर्तते एव सत्तारूपम्। एवञ्च सिद्धान्ती पृच्छति सालक्षण्यं नास्ति ब्रह्म जगतोः इति कथं वक्तुं शक्यते? सालक्षण्यं तु अस्ति एव इति चेत् तदुच्यते येन स्वभावेन कारणभूतं वस्तु इति ग्रन्थः। येन स्वभावेन कारणभूतं वस्तु वस्त्वन्तरात् व्यावृत्तं तस्य स्वभावस्य अनुवृत्तिः कार्यस्य कारणसालक्षण्यम्। पश्यतु, मृदादिभ्यः हिरण्यं येन आकारेण व्यावर्तते स आकारः स्वसंवेद्यः सर्वैरपि ज्ञायते। कश्चित् जनः मृदं हिरण्यत्वेन न उपादत्ते, हिरण्यं वा मृत्वेन न उपादत्ते। येन धर्मेण येन स्वभावेन कारणभूतं वस्तु वस्त्वन्तराद् व्यावृत्तं तस्य स्वभावस्य कार्ये अनुवृत्तिः। मृत् हिरण्यं च वर्तेते। येन स्वभावेन मृत् हिरण्याद् व्यावृत्तं, येन स्वभावेन हिरण्यं मृदो व्यावृत्तं। येन स्वभावेन मृत् हिरण्याद् व्यावृत्ता, येन स्वभावेन हिरण्यं मृदो व्यावृत्तं तस्य स्वभावस्य कार्ये हिरण्यकार्ये रुचकादौ मृत्कार्ये घटादौ अनुवृत्तिः यदि भवति तर्हि घटस्य मृदश्च सालक्षण्यम्।
हिरण्यस्य रुचकस्य च सालक्षण्यम् इति। प्रकृते पश्यामः ब्रह्म हेयप्रत्यनीक ज्ञानानन्द ऐश्वर्य स्वभावम् जगच्च तत्प्रत्यनीक स्वभावम् इति कृत्वा तयोः उपादान उपादेय भावः नास्ति। तदनन्तरं वदति वैलक्षण्येऽपि कार्यकारणभावः दृश्यते। कुत्र चेत् चेतनात् पुरुषात् अचेतनानि केश नख दंत लोमानि जायन्ते। चेतनात् पुरुषात् अचेतनानि केश नख दंत लोमानि जायन्ते। यथा च अचेतनात् गोमयात् चेतनः वृश्चिको जायते। चेतनात् पुरुषात् केशादीनि जायन्ते, अचेतनात् गोमयात् तत्र वर्षाकाले वृश्चिको जायते। चेतनः वर्षाकाले जायते वा कुसुमाञ्जलिकारेण उक्तं वर्षासु गोमयात् चालूकः जायते इति हेमन्तेऽपि न स्यात् इति प्रश्नः कर्तुं न शक्यते इत्युक्तम्, परन्तु जायते। चेतनाच्च ऊर्णनाभेः अचेतनः तन्तुः जायते। एवञ्च विलक्षणयोरपि कार्यकारणभावः स्वीकर्तव्यः किल इति चेत् तत्रापि अचेतनांशे एव कार्यकारणभावः। पुरुषात् केशादीनि जायन्ते इत्यत्र चेतनात् न जायन्ते केशादीनि, अचेतनांशात् केशादीनि जायन्ते। गोमयात् चेतनः वृश्चिको जायते इति अस्ति किल, गोमयात् वृश्चिकशरीरं जायते तावदेव। ऊर्णनाभेः अचेतनस्तन्तुः जायते इत्युक्तं किल, तत्रापि ऊर्णनाभिशरीरस्य, ऊर्णनाभि नाम एड्डुकाल् ऊर्णनाभिशरीरस्य तन्तोः अचेतनस्य च परस्परम् उपादानोपादेय भावः इति। एतावत्पर्यन्तं पूर्वपक्षिणः विलक्षणयोः कार्यकारणभावः न सम्भवति। ब्रह्म विलक्षणं जगत्, अतः जगत्प्रति ब्रह्मणः कारणत्वं न सम्भवति इत्युक्तम्। तत्र प्रश्नः क्रियते, अचेतनत्वेन अभिमत पृथिव्यादिषु अपि चैतन्यं श्रूयते। चैतन्यं श्रूयते इत्यस्य कोऽर्थः, चैतन्यप्रयुक्तं कार्यं श्रूयते। तं पृथिवी अब्रवीत्, पृथिवी तम् अब्रवीत्। चैतन्यप्रयुक्तकार्यं पृथिव्यादिषु श्रूयते। तेन किं ज्ञायते इति चेत् जगति ब्रह्मवैलक्षण्यं नास्ति। चेतनाचेतनात्मके जगति सर्वत्रापि चैतन्यमस्ति इत्यत्र श्रुतिरेव प्रमाणम्। तथैव आपो वा अकामयन्त इति तैत्तिरीय ब्राह्मणे वर्तते। आपो वा अकामयन्त इति। आपः अकामयन्त इति तेह इमे प्राणाः अहं श्रेयसे योधमानाः ब्रह्माणं जग्मुः इत्यस्ति। प्राणाः इन्द्रियाणि अहं श्रेयसे योधमानाः, अहमेव श्रेष्ठः अहमेव श्रेष्ठः इति विवादं कुर्वन्तः ब्रह्माणं जग्मुः इत्यस्ति। तर्हि अचेतनत्वेन अभिमतानामपि चैतन्यप्रयुक्तकार्यं श्रुतिषु श्राव्यते। नदी समुद्रपर्वतादीनामपि चेतनत्वं पौराणिकाः आतिष्ठन्ते। पर्वताः पूर्वं तत्र तत्र नयमानाः आसन्,
इन्द्रेण तावत् पक्षच्छेदः कृतः इति कथा वर्तते। समुद्रस्य चेतनत्वं श्रीमद्रामायणे कथितं वर्तते। सः भगवतः सविधे आगत्य भाषितवान् इत्यादिकमस्ति। नद्याः विषये यथा वर्तते पुराणेषु, तत्र गङ्गा शन्तनो पत्नी आसन् इत्यादिकमस्ति किल। अतः सर्वत्रापि चैतन्यम् अस्ति। अयमेव किल क्लेशः, अयमेव किल वैलक्षण्यहेतुः। तर्हि वैलक्षण्यमेव नास्ति, सालक्षण्यमेव भवति, ब्रह्मकारणकत्वमेव भवतु चेत् तत्र उच्यते अभिमाननीयोपदेशस्तु विशेषानुदृष्टिभ्याम्। यदि चैतन्यम् अस्ति स्वीक्रियतां तर्हि उत्तमस्य चैतन्यं तत्र किं भवति, चैतन्यं नास्ति इत्येव मुख्यः एव। यदि चैतन्यम् अत्र अस्ति इत्युच्यते तर्हि सालक्षण्यम् आयास्यति। ब्रह्मणि सर्वज्ञत्वं सर्वशक्तित्वं सर्वं भवतु नाम, तत्परिणामे जगति तादृशं सर्वं मास्तु, तादृशं सर्वं मास्तु। येन स्वभावेन कारणभूतं वस्तु वस्तुन्तराद्व्यावृत्तं तस्य स्वभावस्य कार्ये अनुवृत्तिः इति उच्यते। सः स्वभावः कः? चैतन्यमेव किल इति अभिप्रायः। तर्हि अचेतनांशस्य कार्यत्वं कथम्? अचेतनांशस्य कार्यत्वम् अचेतन इत्येव नास्ति, अचेतनेषु चैतन्यं श्रूयते किल। नाम शरीरे चैतन्यमस्ति इति वक्तव्यं। तथा नास्ति, चैतन्यमेव आकाशः अस्ति, संस्थानमस्ति इति वक्तव्यं। नद्याः स्थानमस्ति, पर्वतः एतादृशः अस्ति, सर्वत्र चैतन्यमस्ति किल। आम्, तर्हि किं भवति, चैतन्यं तावत् नदी नाम एकं शरीरं, तदन्तर्गतः कश्चित् आत्मा, तत्र चैतन्यमस्ति इति नोच्यते। नदी स्वरूपे एव चैतन्यमस्ति। अचेतनत्वेन अभिमताः ये पदार्थाः तेषु चैतन्यम् अस्ति चेत् वैलक्षण्यं कथमागच्छति इति अभिप्रायः। तत्र वदति अभिमानी व्यपदेशः तु इति। तु शब्दः चोदिताशङ्का निवृत्त्यर्थः। तत्र अभिमानी व्यपदेशः, पृथिव्यादि अभिमानी देवताः व्यपदिश्यन्ते, तं पृथिव्यब्रवीत् इत्यादौ अभिमानिदेवतानां व्यपदेशः। आहुदूरं किमर्थं वर्तते, अन्ताः हिमांसो देवताः इत्यत्र तेज ईक्षत इत्यस्ति। तेजसः अभिमानिदेवता परमात्मैव, अन्यथा तेजसः ईक्षणं कथं सम्भवति, वक्ष्यति। विशेष अनुगतिभ्यां विशेषः विशेषणं देवताशब्देन विशेष्य पृथिव्यादयः अभिधीयन्ते। पृथिव्यादयः देवताशब्देन विशेषिताः अभिधीयन्ते। अन्ताभिमाः तिस्रो देवताः इति तेजोबन्नानि देवताशब्देन विशेष्यन्ते। सर्वाः वै देवताः अहं श्रेयसे विवदमानाः। सर्वाः वै देवताः अहं श्रेयसे विवदमानाः। तत्र देवताशब्देन विशेषणं वर्तते। ते देवाः प्राणे निःश्रेयसं विदित्वा इति। तत्र देवताशब्देन विशेषितत्वं वर्तते तेषु। तेन किं ज्ञायते चेत् यत्र अचेतनस्य चैतन्ययोगः उच्यते तत्र देवताशब्देन विशेषितत्वमपि तत्र दृश्यते। तेन किं ज्ञायते, अचेतनपदार्थे
चैतन्यकार्यं नास्ति, तदभिमानिदेवतायामपि चैतन्यकार्यमस्ति। अनुगतिः अग्निर्वाग्भूत्वा मुखं प्राविशत्, आदित्यश्चक्षुर्भूत्वा अक्षिणी प्राविशत्, वायुप्राणो भूत्वा नासिके प्राविशत् इत्यादिना वागाद्यभिमानित्वेन अग्न्यादीनाम् अनुप्रवेशः श्रूयते। अग्निः वाग्भूत्वा मुखं प्राविशत्, अग्निः वाग्भूत्वा मुखं प्राविशत्, आदित्यश्चक्षुर्भूत्वा अक्षिणी प्राविशत्, वायुः प्राणो भूत्वा नासिके प्राविशत् इत्यादिना वागाद्यभिमानित्वेन अग्न्यादीनाम् अनुप्रवेशः श्रूयते। वागाद्यभिमानित्वेन अनुप्रवेशः। वाग् अग्निः वाग्भूत्वा इत्यस्ति, वागभिमानित्वं प्राप्य मुखं प्राविशतु इति। एवञ्च अभिमानित्वम् अनुप्रवेशश्रुतौ प्रसिद्धं वर्तते। अभिमानित्वेन वागभिमानित्वेन अग्निः अनुप्रविष्टः इति श्रूयते। तथा च विशेष अनुगतिभ्यां विशेषितत्वश्रवणात् अनुगति अनुप्रवेशश्रवणाच्च अतः जगतः अचेतनत्वेन विलक्षणत्वात् ब्रह्मकार्यत्व अनुपत्तेः तर्कानुगृहीत सांख्यस्मृत्यवरोधेन जगतः प्रधानोपादानकत्वमेव वेदान्तैः प्रतिपाद्यते इति। एवं सूत्रद्वयेन पूर्वपक्षं विहाय दृश्यते तु इति समाहितम्। तु शब्दात् पक्षः विपरिवर्तते। जगतः ब्रह्मविलक्षणत्वेन ब्रह्मोपादानकत्वं न सम्भवति इति भवता उक्तम्। तदयुक्तम्। दृश्यते तु विलक्षणयोरपि कार्यकारणभावः दृश्यते। विलक्षणयोरपि कार्यकारणभावः दृश्यते इति। कुत्र? मक्षिकारेः विलक्षणस्य माक्षी इत्यस्य पाठः तथा अस्ति वा? माक्षिक्यमस्ति, अत्रापि माक्षिक इत्यस्ति। अस्ति मक्षिका इत्युक्तादिः। मक्षिकादेः विलक्षणस्य कृम्यादेः तस्मादुत्पत्तिः। तर्हि माक्षिकम् इति समीचीनं। तस्मादित्यस्ति किल? माक्षिकविलक्षण कृम्यादिः माक्षिकात् उत्पद्यते। माक्षिकविलक्षणकृम्यादिः माक्षिकात् उत्पद्यते। माक्षिकं नाम इदं तेनडै तेनडै माक्षिकं। माक्षिकात् विलक्षणः कृम्यादिः। माक्षिकः क्रमेण माक्षिकावतः उद्भूतमपि माक्षिकादेः विलक्षणभूत समानादिगणः। माक्षिकादेः विलक्षणस्य माक्षिकादेः तद्विलक्षणस्य कृम्यात् माक्षिकादेर्विलक्षणस्य कृम्यादेः तस्मात् माक्षिकादेः उत्पत्तिः। मक्षिका इति पाठोद्युक्तः, माक्षिका इति पाठोद्युक्तः। तस्मात् मक्षिका इति पाठे तस्मात् मक्षिकादेः उत्पत्तिः पुल्लिङ्ग शब्दः किल? तत्र अचेतनांशे किल सालक्षण्यम्। तत्र अचेतनांशे एव कार्यकारणभावः। अतः अचेतनांशे सालक्षण्यं वर्तते एव। अचेतनांशे एव कार्यकारणभावः, अचेतनांशे सालक्षण्यं वर्तते एव चेत् तत्र सालक्षण्यं नास्ति सिद्धान्तिना उक्तम्। पूर्वपक्षी स्मारयति स्वकीययुक्तं। मया किम् उक्तम्? कार्यकारणभावः तादृशस्थले
अचेतनांशे एव अचेतनांशे तु सालक्षण्यं वर्तते किल चेत् न तावता कार्यकारणयोः भवदभिमत सालक्षण्यसिद्धिः तत्र उच्यते यथा कथञ्चित् सालक्षण्यम् उच्यते वा यथा कथञ्चित् सालक्षण्यम् इत्युच्यते सर्वस्य सर्वसालक्षण्यं वर्तते इति कृत्वा सर्वस्मात् सर्वोत्पत्तिप्रसङ्गः अतः वस्तुनः वस्तुन्तरात् व्यावृत्तिहेतुभूतः यः आकारः वस्तुनः कारणस्य वस्तुन्तरात् व्यावृत्तिः या तद्धेतुभूतः यः आकारः तस्य अनुवृत्तिः सालक्षण्यम् इति भवता उक्तम् तत्र माक्षिकादिभ्यः कृम्याद्युत्पत्तौ सः नियमः न दृश्यते सः नियमः माक्षिकादिभ्यः माक्षिकं नाम मधु ते नडयति उच्यते ते नडयति तदेव माक्षिकम् इत्युच्यते माक्षिकम् इति पाठः एव युक्तः मक्षिका इति मास्तु तत्र माक्षिकादिभ्यः कृम्याद्युत्पत्तौ माक्षिकादिभ्यः कृम्याद्युत्पत्तौ स नियमः त्यक्त एव इति अतः ब्रह्मविलक्षणस्यापि जगतः ब्रह्मकार्यत्वं न अनुपन्नम् अयमाशयः माक्षिकं वर्तते कृमिः वर्तते तत्र उभयोरपि चेतनत्वं वर्तते अचेतनांशे सालक्षण्यं वर्तते इत्युक्तं किल अचेतनांशे सालक्षण्यं कुत्र अस्ति अचेतनांशे सालक्षण्यम् इत्युक्तौ येन केनचित् रूपेण सालक्षण्यम् इति भवता वक्तुं न शक्यते येन केनचित् रूपेण सालक्षण्यम् इत्युक्तौ सर्वस्मात् सर्वस्य उत्पत्तिप्रसङ्गः माक्षिकम् अचेतनमेव स्वीक्रियताम् तस्य यः आकारः वस्तुन्तरात् व्यावर्तकः सः आकारः कृम्यादौ अनुवर्तते वा नास्ति न हि मृत् हिरण्य घट मकुटादिष्विव वस्तुन्तरव्यावृत्तिहेतुभूतः असाधारणाकारानुवृत्तिः हेतुभूतः असाधारणाकारानुवृत्तिः इति पाठः वर्तते तत् कथमस्ति इव वस्तुन्तरव्यावृत्तिहेतुभूतः असाधारणाकार हेतुभूत असाधारणाकार अनुवृत्तिः माक्षिक गोमय कृमिवृश्चिकादिषु दृश्यते पश्यतु माक्षिकात् कृमिः जायते गोमयात् वृश्चिकः जायते वृश्चिकं वा वृश्चिकः वृश्चिकम् इति प्रयोगः वर्तते वृश्चिकः वृश्चिकः तत्र गोमयात् वृश्चिकः जायते तत्र अचेतनांशे एव कार्यकारणभावः इति स्वीक्रियताम् तथापि सालक्षण्यम् अस्ति वा गोमयं त्यक्त्वा वृश्चिकः दृश्यते तदानीं गोमयस्य स्मरणम् आगच्छति वा यथा घटस्य दर्शने मृदः स्मरणम् आगच्छति कृषकस्य दर्शने हिरण्यस्य मूलभूतस्य स्मरणम् आगच्छति तथा नागच्छति असदिति चेन्न प्रतिषेधमातृत्वात् यदि कार्यभूतात् जगतः कारणभूतं ब्रह्म विलक्षणम् इति स्वीक्रियते तर्हि कार्यकारणयोः द्रव्यान्तरत्वम् आगतम् कार्यकारणयोः द्रव्यान्तरत्वम् आगतम् द्रव्यान्तरत्वे सति कारणे परस्मिन् ब्रह्मणि कार्यं जगत् न विद्यते इति भविष्यति कार्यकारणयोः वैलक्षण्यं भवता अङ्गीकृतम् कार्यकारणयोः वैलक्षण्यं त्वया अङ्गीकृतम् पूर्वपक्षी पृच्छति अङ्गीकृतं चेत् कारणभूते परस्मिन् ब्रह्मणि कार्यभूतं वस्तु नास्ति इति असत्कार्यवादः भविष्यति असतः
जगतः उत्पत्तिः प्रसज्यति तथा द्रव्यान्तरत्वं भवति किल पूर्वं कार्यकारणयोः वैलक्षण्यं यदि स्वीक्रियते तर्हि कारणभूतं द्रव्यं कार्यभूतं द्रव्यं च परस्परं भिन्नम् आपतितं परस्परं भिन्नम् आपतितं परस्परं भिन्नम् आपतितं चेत् कार्यभूतम् इदं वस्तु पूर्वं नाभवदिति किल अर्थः यदा कारणमात्रम् आसीत् तदानीं तु इदं कार्यं नासीदिति किल अर्थः कारणे ब्रह्मणि कार्यं जगत् न विद्यते कुतः सप्तमी प्रयोगः कुतः इति चेत् सत्कार्यवादः साङ्ख्यानां ते किं वदन्ति मृदि घटः अस्ति इति वदन्ति कारकव्यापारेण घटस्य अभिव्यक्तिः इति स्वीकुर्वन्ति तिले तैलम् असत्कार्यवादः प्रसज्यते कारणे कार्यं जगत् न विद्यते सालक्षण्यं नास्ति इत्युक्तौ द्रव्यान्तरत्वम् आपद्यते चेत् पूर्वमिदं नासीत् इति चेत् असत्कार्यवादः इति चेत् तत्र असत एव उत्पत्तिः प्रसज्यते चेत् नैतदेवं कार्यकारणयोः सालक्षण्यनेव प्रतिषेधमात्रमेव पूर्वसूत्रे अभिप्रेतं दृश्यते तु सूत्रे कार्यकारणयोः सालक्षण्य नियम प्रतिषेधमात्रं विवक्षितं सालक्षण्यनियमः नास्ति सालक्षण्यमेव नास्ति इति वयम् उच्यते सालक्षण्यनियमः नास्ति सालक्षण्यं कुत्रचित् भवत्येव सालक्षण्यनियमः बहुत्र भवति परन्तु सालक्षण्यनियमः प्रतिषिद्धः पूर्वस्मिन् सूत्रे एकद्रव्यत्वं तु न त्यक्तं न तु कारणात् कार्यस्य द्रव्यान्तरत्वं तत्र अभिप्रेतम् इति योजनीयम् कारणभूतं ब्रह्मैव स्वस्मात् विलक्षणजगदाकारेण परिणमते इत्येतत्तु न परित्यक्तम् कारणात् कार्यस्य द्रव्यान्तरत्वं नाभिप्रेतं न तु कारणात् कार्यस्य द्रव्यान्तरत्वम् अभिप्रेतम् इति योजनीयम् द्रव्यान्तरत्वं न तु अभिप्रेतम् तदेव उपपादयति कारणभूतं ब्रह्मैव स्वस्मात् विलक्षणजगदाकारेण परिणमते इत्येतत्तु न परित्यक्तम् ज्ञायते वा तद् उपपादयति वैलक्षण्यम् अदेव उच्यते वैलक्षण्यम् इत्यस्य कोऽर्थः भेदः इति नार्थः वैलक्षण्यम् इत्यस्य कोऽर्थः इति चेत् यावत्तकाकारः अननुवृत्तिः तावदेव सूक्ष्मचेतनाचेतनविशिष्टत्वेन ब्रह्म अस्ति इदानीं स्थूलचेतनाचेतनविशिष्टं भवति सूक्ष्मचेतनाचेतनविशिष्टत्वाकारस्य इदानीं नास्ति तावदेव कारणाकारः नास्ति कारणाकारः इदानीं नास्ति तावदेव कारणभूतं ब्रह्मैव तस्मात् विलक्षणजगदाकारेण परिणमते इत्येतत्तु न परित्यक्तम् कृमिमाक्षिकयोरपि सति च वैलक्षण्ये कुण्डलहिरण्ययोरिव द्रव्यैक्यम् अस्त्येव पश्यतु माक्षिकं कृमिश्च अत्र कुण्डलहिरण्ययोः यथा वा द्रव्यैक्यं तद्वत् माक्षिकस्य कृमेश्च द्रव्यैक्यम् अस्ति इति वदति अयमाशयः माक्षिकं तु एतादृशाकारं वर्तते ततः कृमयः उत्पद्यन्ते माक्षिकमेव कृमिरूपेण परिणतम् माक्षिके बहवः चेतनाः सन्ति तत्र एकः चेतनः कृमिशरीरविशिष्टः जातः एवञ्च कृमिमाक्षिकयोरपि सति च वैलक्षण्ये कुण्डलहिरण्ययोरिव द्रव्यैक्यम् अस्त्येव इति
इयं पङ्क्तिरस्ति किल कारणभूतं ब्रह्मैव स्वस्मात् विलक्षणजगदाकारेण परिणमते चेतस्तु न परित्यक्तम् अत्रैव महान् विचारः उपनिषद्भाष्ये स्वस्मात् विलक्षणजगदाकारेण परिणमते वैलक्षण्यम् उच्यते तच्च वैलक्षण्यम् यदि ब्रह्मैव कारणं ब्रह्मैव कार्यम् इत्युच्यते तत् कथं सङ्गच्छति इति चेत् सिद्धान्तस्तु अयमेव विशिष्टं कारणं विशिष्टं कार्यं न तु कारणात् कार्यस्य द्रव्यान्तरत्वम् अभिप्रेतम् इत्युक्तम् इयं पङ्क्तिः दृश्यते चेत् विशिष्टं ब्रह्मैव कारणं विशिष्टं ब्रह्मैव कार्यं वैलक्षण्यं वक्तव्यं चेत् ब्रह्मस्वरूपे वैलक्षण्यं वक्तुं न शक्यते अतः विशेषणांशे वैलक्षण्यमस्ति तदादाय वैलक्षण्यं वक्तव्यम् इति सिद्धान्तः समान आकाराः न वर्तन्ते वैलक्षण्यं तु स्थूलत्वमिति अस्ति किल व्यावर्तकाकारः अनुवर्तते तदेव व्यावर्तकाकारः इत्युक्तौ सूक्ष्मचेतनाचेतनविशिष्टं ब्रह्म सृष्टेः प्राक् आसीत् किल तदिदानीं नास्ति इति वक्तव्यं किल प्रपञ्चे दृश्यमानः यः ब्रह्मणः आकारः दृश्यमानः प्रपञ्चे इदानीं संसारदशायां शास्त्रप्रतिपन्नः यः ब्रह्मणः आकारः सः आकारः पूर्वं नासीत् किल तत्तु पिण्डत्वघटत्वावस्था एव मूलभूत आकारस्तु समानः पिण्डत्वं बुद्धबुद्धनोदरादिमत्वं तद्वदेव मृत्तिकात्वम् इति उभयत्र समानः तदेव भोः तदेव उच्यते तत्र पिण्डत्वघटत्ववती इत्युच्यते भवता परन्तु अत्र वैचित्र्यमस्ति वा न वा अस्मत् सिद्धान्ते विशिष्टम् एव कार्यकारणं चेत् अस्य अधिकरणस्य कथं उच्यते वा सङ्गमनं वा अस्य अधिकरणस्य तदेव भोः एवमेव पृष्ट्वा उपनिषद्भाष्ये इदमधिकरणम् असङ्गतं भवेत् इति पृष्ट्वा उपनिषद्भाष्यकारैः किं कृतं सूक्ष्मचेतनविशिष्टत्वेन रूपेण ब्रह्म स्व अपृथक्सिद्ध एकदेशं स्थूलचेतनात्मकप्रपञ्चं प्रति कारणं ब्रह्म प्रति न कारणं ब्रह्म कारणं कार्यं स्थूलचेतनाप्रपञ्च वदामि तर्हि ब्रह्मकारणम् इत्युक्ते ब्रह्म पूर्वमस्ति इदानीम् अस्ति अतः कारणतावच्छेदकं सूक्ष्मचेतनाचेतनविशिष्टत्वम् इति स्थितिः कार्यं स्थूलचेतनाचेतनप्रपञ्चम् तर्हि एकमेव कार्यकारणयोः एकत्वं तु न त्यक्तं द्रव्यान्तरत्वं तु न तु अभिप्रेतम् इति भाष्यविरोधः भवति किल तत्रैव व्याख्यानं क्रियते तैः द्रव्यान्तरत्वं नाभिप्रेतम् इति चेत् द्रव्याभेदः अस्ति किल अर्थः अभेदस्तावत् तदधीनसत्ताकत्वरूपम् तद् भवति अनन्या राघवेणां भास्करेण प्रभायत इत्याद्युक्तम् अनन्यत्वमेदस्ति नाम तदधीनसत्ताधीनसत्ताकत्वाभावः तादृशमेव ऐक्यं भाष्यकारेण विवक्षितम् एवम् उच्यते चेत् वैलक्षण्यमपि सम्पादितं भवति न तु कारणात् कार्यस्य द्रव्यान्तरत्वम् इति पङ्क्तिरपि साधिता भवति तत्र तु ऐक्यमिति शब्दः नास्ति किल भाष्ये सूत्रकारेणापि तदनन्यत्वम् आरम्भशब्दादिभ्यः इत्येव उक्तम् ऐक्यमिति नोक्तं किल यदधीना यस्य सत्ता तदित्येव भण्यते इत्यादिकं सर्वम् आनीय उपनिषद्भाष्ये महान् विचारः कृतः विलक्षणत्वादिगणस्य सार्थक्यं न उपादितम् परन्तु साम्प्रदायिकाः इदं न स्वीकुर्वन्ति साम्प्रदायिकमतरीत्या मया उच्यते साम्प्रदायिकमतरीत्या कथम् उत्पादनीयं विशिष्टं ब्रह्मकारणं विशिष्टं ब्रह्मकार्यं माक्षिकत्रिदृष्टान्तः भाष्यकारेण कथ्यते किल
तत्र किं वक्ष्यते भवता? तत्र वैलक्षण्यं कथमुच्यते? वैलक्षण्यम् अस्ति उच्यते किल? कथमुच्यते? माक्षिकत्वं तु नास्ति। प्रत्यक्ष माक्षिकत्वं न तत्र उल्लिख्यमानधर्म एव विद्यते। उल्लिख्यमानधर्मः अत्रापि उल्लिख्यमानधर्मः सूक्ष्मचेतनाचेतनविशिष्टत्व यदा आसीत् तदानीम् अविभागापत्तिः आसीत् किल? अविभाग एकीभावः आसीत्। इदानीं तथा नास्ति। तत्र घटपटादिरूपेण तत्र पृथक्तया ब्रह्मापेक्षया एते पदार्थाः पृथक्तया ज्ञातुम् अर्हाः किल वर्तन्ते। इदमेव वैलक्षण्यम्। साम्प्रदायिकपक्षेपि वैलक्षण्यं वक्तुं शक्यते। विशिष्टं साम्प्रदायिकपक्षे एव अस्माभिः तत्र आश्रयणीया। यथा शुद्धप्रकाशिकायां त्रयः पक्षाः उक्ता वर्तते। उपनिषद्भाष्यकारैरपि पक्षद्वयमपि उक्तम्। मम पक्षः द्वितीयपक्षः एव ग्राह्यः तैरपि नोक्तम्। अपीतौ तद्वत्प्रसङ्गात् असमञ्जसम् इति अत्र पुनः शङ्का। अपीतौ अपीतिः अप्ययः अपीतौ अप्ययपूर्वकसृष्टिः दृश्यते। तद्वत्प्रसङ्गात् सदैव सौम्यमग्र आसीत् आत्मा वा इदमेक एव अग्र आसीत् इत्यादिषु अप्यय अवस्था उपदेशपूर्वकत्वदर्शनात् सृष्ट्यादेः इति अपीतौ इत्यनेन अप्ययपूर्वक सृष्टिरपि ग्राह्या। कुतः इति चेत् तत्र सृष्टिप्रकरणे सर्वत्रापि अप्ययावस्था पूर्वकमेव सृष्टिः उपदिश्यते। सृष्टिप्रकरणे सर्वत्रापि अप्ययावस्था उपदेशपूर्वकमेव सृष्टिः उच्यते किल? तदेव सौम्येन अग्रासीत् एकमेव द्वितीयम् इत्यत्र प्रलयः उक्तः, सृष्टिः नोक्ता सृष्टिर्नोक्ता, प्रलयः किल उक्तः। सदैव सौम्येनमग्रासीत् एकमेव अद्वितीयम् आसीत्। तदनन्तरमेव सृष्टिः उक्ता। यत्र यत्र सृष्टिः उक्ते तत्र प्रलयपूर्वकत्वमस्ति। यदि कार्यकारणयोः द्रव्यैक्यम् अभ्युपगतम् तर्हि तदा कार्यस्य जगतः ब्रह्मणि अप्ययसृष्ट्यादिषु सत्सु ब्रह्मण एव तत्तदवस्थान्वये इति कार्यगताः सर्वे अपुरुषार्थाः ब्रह्मणि प्रसज्येरन्। तत्र यदि कार्यकारणयोः ऐक्यं स्वीक्रियते तदा कार्यस्य जगतः ब्रह्मणि अप्ययसृष्ट्यादिषु सत्सु ब्रह्मणि अप्ययसृष्ट्यादिषु सत्सु अप्ययसृष्ट्यादयः यदा भवन्ति तदानीं ब्रह्मण एव तत्तदवस्थान्वयः भवति। तत्तदवस्थान्वयः नाम ब्रह्मणः एव अप्ययः सृष्टिः सर्वं ब्रह्मणः एव भवति इति कृत्वा कार्यगताः अपुरुषार्थाः ब्रह्मणि प्रसज्येरन्। यथा सुवर्णे इव कुण्डलगता विशेषः। कुण्डले कश्चित् विशेषः भवति चेत् सुवर्णे यथा भवति किल। सुवर्णे कुण्डलगताः विशेषाः सुवर्णगताः भवन्ति। कुण्डले कश्चित् परिणामः भवति गम्यताम्। सुवर्णे एव परिणामः इति उच्यते किल। ततश्च वेदान्तवाक्यं सर्वम् असमञ्जसं स्यात् तद्वत्प्रसङ्गात् इत्यस्य अर्थः अपीतौ अप्ययपूर्वकसृष्ट्यादौ तद्वत्प्रसङ्गात् कार्यवत्प्रसङ्गात् इत्यर्थः। कार्यवत्प्रसङ्गात् असमञ्जसं वेदान्तवाक्यं सर्वम् असमञ्जसं भवति। असमञ्जसं इत्यस्य कोऽर्थः यः सर्वज्ञः सर्ववित् अपहतपापावजनो मृत्युः न तस्य कार्यं करणञ्च विद्यते। कार्यं नाम इन्द्रियं वा कार्यं नाम शरीरं
करणं नाम इन्द्रियं न तत्समश्चात् व्यतिरिक्त दृश्यते तयोरन्यः अन्यतरः पिप्पलं स्वादु अस्ति कर्मफलं स्वादु अस्ति अनीशश्चात्मा बध्यते भोक्तृभावात् अनीशया शोषति मुख्यमाना इति एकस्मिन्नेव वस्तुनि येषां परस्परविरुद्धानां प्रसक्ते ज्ञायते वा एकस्मिन्नेव वस्तुनि येषां परस्परविरुद्धानां प्रसक्तिः वर्तते इदं पूर्वसूत्रम् एवम् एकस्मिन्नेव वस्तुनि येषां परस्परविरुद्धानां प्रसक्तिर्वर्तते असमञ्जसम् इति शब्दस्य व्याख्यानं एवं कृतमस्ति अपीतौ सृष्ट्यादौ सति इति योजनीयं सति सप्तमी अप्ययपूर्वकसृष्ट्यादौ सति तद्वत् प्रसङ्गात् कार्यवत् प्रसङ्गात् तर्हि कार्यगताः अपुरुषार्थाः सर्वेपि कारणे प्रसज्यन् असमञ्जसमिति कथनकाले कारणभूते ब्रह्मणि बहवः गुणाः उक्ताः तैः साकं बहवः अपुरुषार्थापि प्रसज्यन् तर्हि परस्परविरोधः भविष्यति ब्रह्मणः उभयमपि भविष्यति तदेव भगवता वेदान्तमन्दिरे उक्तं तथा देवदत्तस्य एकस्मिन् वक्तिनि चन्दनाङ्गेपाः अपरत्र अनलः एकत्र हस्ते चन्दनानुलेपः द्वितीयहस्ते तत्र अनलः भवति चेत् यथा युक्तं तद् ब्रह्माज्ञानवादानपि पापीयानां भेदाभेदपक्षः इति भाष्यकारेण उक्तम् एकस्मिन्नेव वस्तुनि येषां परस्परविरुद्धानां प्रसक्तेः चेचिद्वस्तुशरीरकस्य परस्यैव ब्रह्म कार्यकारणभावात् शरीरभूत चेचिद्वस्तुगतत्वाच्च दोषाणां न शरीरिणि ब्रह्मणि कार्यावस्थे कारणावस्थे च प्रसङ्गैति अत्र अपीतो तद्वत्प्रसङ्गादिति सूत्रे पूर्वपक्षः कृतः पूर्वपक्षव्याजेन शरीरलक्षणम् अस्माकम् इष्टं किञ्चित् न सेत्स्यति इति उपवाद्यते पूर्वपक्षिणा सामान्यतः भवता को दोषः उक्तः ब्रह्मण्येव कार्यगताः अपुरुषार्थाः प्रसज्येरन् इति तत्र पूर्वपक्षी सिद्धान्ती वदति शरीरे दोषाः भवन्तु शरीरिणि ब्रह्मणि नियन्तरि आत्मभूते एते दोषाः न स्पृशन्ति कार्यकारणभावः कथं स्वीकृतः चेचिद्वस्तु शरीरकस्य परस्य ब्रह्मणः स्वीकृतः शरीरभूते चेतने अचेतने च ये दोषाः ते शरीरिणि ब्रह्मणि न प्रसज्यन्ते कार्यावस्थं ब्रह्म वा भवतु कारणावस्थं ब्रह्म वा भवतु इति चेत् तदयुक्तम् कुतः जगद्ब्रह्मणोः शरीरशरीरभावस्यैव असम्भवात् जगद्ब्रह्मणोः शरीरशरीरभावः एव वक्तुं न शक्यते यदि शरीरशरीरभावः न सम्भवति तर्हि मया आपादिताः दोषाः सन्त्येव आपादिताः दोषाः सन्त्येव यदि शरीरशरीरभावः नास्ति तदानीं मदुक्ताः दोषाः सम्भवन्ति यदि शरीरशरीरभावः अस्ति इत्युच्यते तदानीमपि शरीरसम्बन्धप्रयुक्ताः दोषाः भवन्ति वयं शरीरिणः अस्माकं शरीरसम्बन्धात् ये दोषाः भवन्ति ते दोषाः तत्र भवन्त्येव इति नहि केचिद्वस्तुनोः ब्रह्मणा शरीरत्वं सम्भवति वस्तुतः शरीरशरीरभावे एव अयुक्तः इत्युच्यते शरीरशरीरभावः एव नास्ति कथं चेतनाचेतनाः परस्य ब्रह्मणः कथं शरीरत्वं भजन्ते इति कुतः
का भवता मनोपत्ति शरीरं नाम कर्म फलरूप सुखदुःखोपभोग साधनभूत इंद्रियाश्रयः पंचवर्ति प्राणाधीन धारणा पृथिव्यादिभूतसंघात विशेषः। भाष्यकारेण एवं शरीरलक्षणं कुत्रापि दृष्टं वा इति चेत् लोकवृत्तिम् अनुसृत्य इदम् उक्तम्। चेष्टेन्द्रियार्थाश्रये शरीरम् इति सूत्रम्। तत्र एतावान् अर्थः नास्ति। कर्मफलभूत सुख दुःख भोग साधनभूत इन्द्रियाश्रयः। कर्मफलभूतं किं सुखं वा दुःखं वा, कर्मफलभूतं सुखं वा दुःखं वा अथवा सुखदुःखभोगः, तत्साधनभूत इन्द्रियाश्रयत्वम्। पंचवृत्ति प्राणाधीन धारणत्वम्। पंचवृत्तिरूपः यः प्राणः, प्राणापान व्यानोदान इत्यस्ति किल, समान प्राणापान व्यानोदान समानः इति पंचवृत्ति प्राणः। पंचवृत्ति प्राणाधीन धारण विशिष्टः। यस्य धारणं पंचवृत्ति प्राणाधीनम् पृथिव्यादिभूत संघात विशेषः। लोके वा वेदे वा तथाविधस्य वस्तुनः शरीरत्वम् इति प्रसिद्धिरस्ति। परमात्मनः अपहतपाप्मा विजरः अनश्नन्या अभिचाकशीति अपाणिपादो जवनो गृहीत पश्यत्य चक्षुः स्वचनोत्य कर्णः अप्राणो ह्यमनाः इत्यादिभिः कर्म तत्फल भोगयो अभावात्। परमात्मा कीदृशः? अपहतपाप्मा विजरः। अपहतपाप्मा पापसम्बन्धः नास्ति। पापसम्बन्धो नाम पापफलभाक् सः न भवति। अनश्नन्या अभिचाकशीति। अनन्तरम् इन्द्रियादिकं नास्ति। अपाणिपादः जवनो गृहीत। जवनः वेगवान् इत्यर्थः। पश्यत्य चक्षुः सशृणोति अकर्णः अप्राणो हि अमनः शुभ्रः इत्यादि कर्म तत्फल भोगयो अभावात्। कर्म तत्फल भोगौ परमात्मनः न भवतः। प्रथम विशेषणं नास्ति। प्राणवत्वं नास्ति। पंचवृत्ति प्राणाधीन धारणत्वं नास्ति। अपि च पृथिव्यादिभूत संघात विशेषः इत्युक्तं किल, तृतीयं विशेषणं। तत् कथञ्चित् सम्भवेत्। अचेतनः स्वीक्रियते चेत् परमात्मानं प्रति पृथिव्यादिभूत संघातस्य शरीरत्वं कथञ्चित् वक्तुं शक्यते। तथापि चेतनस्य शरीरत्वं कथं वक्तुं शक्यते? तदेव वदति न च अचेतनव्यष्टिरूप तृणकाष्ठादीनां समष्टिरूपस्य भूतसूक्ष्मस्य च इन्द्रियाश्रयत्वात् सम्भवति। अचेतनव्यष्टिपदार्थाः लिङ्गानन्तरपदार्थः घटपटादयः तत्र इन्द्रियाश्रयत्वमस्ति वा? नास्ति। भूतसूक्ष्ममस्ति किल, तत्र इन्द्रियाश्रयत्वमस्ति वा? तत्रापि नास्ति। किञ्च पृथिव्यादिसङ्घातत्वं भूतसूक्ष्मस्य नास्ति। भूतसूक्ष्मस्य पृथिव्यादि संघातत्वं नास्ति। अत्र व्याख्याने श्रुतप्रकाशिकायां चेष्टेन्द्रियार्थाश्रय शरीरम् इत्युक्तं किल, पंचवृत्ति प्राणाधीन इत्यनेन चेष्टाश्रयत्वम् उक्तम्। सुखदुःख भोगसाधनभूत इन्द्रियाश्रयत्वम् इत्यनेन भोगायतनत्वम् उक्तम्। इन्द्रियाश्रयत्वं च उक्तम्। त्रीणि विशेषणानि सूत्रे उक्तानि न्यायसूत्रे। त्रीणि विशेषणानि इन्द्रियाश्रयः सुखदुःख भोगसाधन इति पंचवृत्ति प्राणाधीन धारणः इति च त्रिभिः विशेषणैः लभ्यन्ते। त्रीणि विशेषणानि लभ्यन्ते इति लिखितं वर्तते। चेतनस्य ज्ञानैकाकारस्य सर्वमेतत् सुतरां न सम्भवति। पंचवृत्ति प्राणाधीन धारणत्वम्, इन्द्रियाश्रयत्वं, सुख दुःख भोग साधन इन्द्रियाश्रयत्वं, पृथिव्यादि सम्भूत संघात विशेषत्वम्, एतत् सर्वं न भवति।
भोगायतनं नाम भोगसाधनविशेष भोग अवच्छेदकम् इति दीपिकायां लिखितम् यदवच्छेदेन आत्मनि भोगः जायते भोगायतनं शब्दस्य भोगावच्छेदकम् इति व्याख्यानं नैयायिकैः कृतम् अत्र तु श्रुतप्रकाशिकाचार्यै भोगसाधनमित्येव अर्थवर्णनं कृतं परन्तु भोगसाधनविशेषम् सर्वं भोगसाधनं भोगायतनं नास्ति इति परन्तु भगवता आयतनशब्दस्य अधिकरणमिति अर्थः स्वीकृत्य खण्डनमपि कृतमस्ति भोगायतनत्वं शरीरत्वम् इत्यपि वक्तुं न शक्यते भोगायतनत्वं नाम न च भोगायतनत्वं शरीरत्वमिति शरीरत्वसम्भवः भोगायतनत्वं शरीरत्वमिति शरीरपदप्रवृत्तिनिमित्तमिति शरीरत्वं चेतनस्य सम्भवति इति न च कुतः आयतनशब्दस्य अधिकरणमित्यर्थः इति स्वीक्रियते भोगायतनेषु गृहादिषु शरीरत्वं प्रसिद्धं नास्ति लोके कोऽपि स्वगृहं मम शरीरम् इति न वदति यत्र वर्तमानस्यैव सुखदुःखोपभोगः इति वक्तव्यम् यत्र वर्तमानस्यैव सुखदुःखोपभोगः तदेव भोगायतनम् इति यद्युच्यते तदपि अयुक्तम् परकाय प्रवेश जन्म सुखदुःखोपभोगायतनस्य परकायस्य प्रविष्टशरीरत्व अप्रसिद्धे अत्र कश्चित् जनः परकायप्रवेशं कृतवान् परकायप्रवेशेन सुखदुःख उपभोगः जातः तदायतनं परकायः तस्य परकायस्य प्रविष्टं प्रति शरीरत्व प्रसिद्धं नास्ति अस्य इदं शरीरमिति व्यवहारः नास्ति किञ्च स्वतःसिद्धनित्यनिरतिशयानन्दः भगवान् स्वतःसिद्ध नित्यनिरतिशयानन्दः तस्य चेतनाः वा अचेतनाः वा आयतनम् इति निर्बन्धो नास्ति यत्र वर्तमानस्यैव सुखदुःखोपभोगो भवति इत्युक्तौ भगवता दुःखोपभोगः मास्तु सुखोपभोगः अस्ति किल भगवतः चेतनाः शरीरम् इत्युक्तौ चेतने वर्तमानः एव भगवान् सुखवान् भवति इति नास्ति किल स्वतःसिद्धनिरतिशयानन्दस्य स्वतःसिद्धनित्यनिरतिशयानन्दस्य ईश्वरस्य भोगं प्रति चिदचितोः आयतनत्वनियमः यत्र वर्तमानस्यैव इति नियमः उक्तः किल स नियमः भगवद्विषये नास्ति एतेन भोगसाधनमात्रस्य शरीरत्वं प्रत्युक्तम् अथमतम् इतः परं वदति यदिच्छाधीन स्वरूपस्थितिप्रवृत्ति यत् तत् तस्य शरीरम् इति अनन्तरं यदिच्छाधीन स्वरूपस्थितिप्रवृत्ति यत् तत् तस्य शरीरम् मम शरीरम् इति व्यवहृतम् इदं वर्तते व्यवह्रियमाणम् इदं मदिच्छाधीन स्वरूपस्थितिप्रवृत्ति इति चेत् तत्र कथं समन्वयः सर्वस्य चेतनस्य अचेतनस्य भगवदिच्छाधीन स्वरूपस्थितिप्रवृत्तित्वात् ईश्वरशरीरत्वं सम्भवति इति चेत् तर्हि ईश्वरशरीरत्वं सर्वेषु चेतनेषु अचेतनेषु वक्तुं शक्येत अस्मत्शरीरेषु समन्वयः न भवति शरीरतया प्रसिद्धेषु तत्तच्चेतनेच्छायत्तस्वरूपत्वं नास्ति मम इच्छया मम शरीरं जातं वा अनन्तरं रुग्णशरीरमस्ति किल तस्य तदिच्छाधीनप्रवृत्तित्वं नास्ति एवमेव मदिच्छाधीन प्रवृत्तित्वं मम शरीरस्य नास्ति तर्हि रुग्णशरीरस्य तदिच्छाधीनप्रवृत्तित्वं नास्ति स्थितिः इति एकः अंशः वर्तते किल मृतशरीरस्य तदा यत्तस्थितित्वं नास्ति मृतशरीरस्य तदा यत्तस्थितित्वं नास्ति
तत्तु चेतना एव नास्ति, इच्छा अपि नास्ति नास्ति किल, तर्हि चेतनेच्छा शरीरस्थितिरस्ति चेतना नास्ति तदा यत्र स्थितित्वं नास्ति, स्थितिः अस्ति, चेतनेच्छा यत्र स्थितिः नास्ति किल इति। सालभञ्जिकासु, सालभञ्जिका नाम बोम्म, तत्र चेतनेच्छाधीनस्वरूपस्थितिः प्रवृत्तिषु सालभञ्जिका नाम बोम्मलाट्टमिति उच्यते किल, तत्र यत् बोम्म वर्तते तदेव सालभञ्जिका, तत्र चेतनेच्छाधीनस्वरूपस्थितिः प्रवृत्तित्वं वर्तते, परन्तु तच्छरीरत्वव्यवहारः नास्ति। किञ्च चेतनः नित्यः, प्रवृत्तिः भवति, सर्वमस्ति भोः। सालभञ्जिकायां चेतनः कश्चित् जनः किं करोति, हस्तेन किञ्चित् सूत्रविशेषं वा दण्डविशेषं वा आश्रित्य सालभञ्जिकां स्वयं निर्माय रक्षणापि कृत्वा प्रवर्तयति, सूत्रद्वारेण वा अन्येन प्रकारेण प्रवर्तयति किल। चेतनेच्छा यत् स्वरूपस्थितिः प्रवृत्तित्वं वर्तते, परन्तु तस्य शरीरमिति व्यवहारः नास्ति। चेतनः नित्यः, ईश्वरेच्छा यत् स्वरूपत्वं तस्य नास्ति। चेतनः नित्यः, तस्य ईश्वरेच्छा यत् स्वरूपत्वं नास्ति, अतः न तच्छरीरत्वसम्भवः। नित्यस्य ईश्वरेच्छायत्व स्वरूपत्वं नास्ति इति पूर्वपक्षिणा उच्यते। एवम् अत्र सिद्धान्ती पृच्छति, सिद्धान्ति छायया कश्चित् प्रश्नः क्रियते, यद् यदेक नियाम्य यदेक धार्यं यस्यैव शेषभूतं तत् तस्य शरीरम् इति द्रव्यत्व अघटितं किञ्चित् लक्षणं क्रियते, क्रियादिषु व्यभिचारादिति खण्डनम्। यदेक नियाम्यं यदेक धार्यं यस्यैव शेषभूतं, यस्यैकशेषभूतम् इति पङ्क्तिरस्ति, यस्य एकशेषभूतं तत्तस्य शरीरम् इत्युक्तौ क्रियादिषु व्यभिचारः, क्रियादिषु अपि तद्वस्ति, परन्तु क्रियायाः शरीरत्वव्यवहारः नास्ति। अतएव भगवता अग्रे द्रव्यत्वघटितं लक्षणं वक्ष्यते। अशरीरं शरीरेषु अपाणिपादो जवनो गृहीता इत्यादिभिश्च ईश्वरस्य शरीराभावः प्रतिपाद्यते। अशरीरं शरीरे सर्वस्थेषु अवस्थितं महान्तं विभुमात्मानं मत्वा धीरा न शोचति इति भगवतः शरीराभावः उक्तः। तर्हि भगवतः इदं सर्वं शरीरमिति भवता उच्यते कथम्? अपाणिपादः इति कथनेनैव शरीराभावः लभ्यते। मणिपादादिकं नास्ति, शरीरं नास्ति तत्र। अतः जगद्ब्रह्मणोः शरीरशरीरभावः एव नास्ति चेत् तत्सम्भवे च शरीरशरीरभावः यदि सम्भवति तदानीं ब्रह्मणि दोषप्रसङ्गात् ब्रह्मकारणवादे वेदान्तवाक्यानाम् असामञ्जस्यं। ब्रह्मकारणवादः यदि स्वीक्रियते तर्हि वेदान्तवाक्यानाम् असमञ्जसत्वं भवति इति पूर्वपक्षः। तत्र खण्डनं क्रियते न तु दृष्टान्तभावात् इति। न तु शब्दः तत्र हेयसम्बन्धगन्धस्य असम्भावनीयतां द्योतयति। नैवम् असामञ्जस्यं, न एवम् असामञ्जस्यं, न इति पूर्वेण अन्वेति। नवग्रात्मोपदेशादितिवत् न इति पूर्व न भवदुक्तं यत् असामञ्जस्यं, भवदुक्तरीत्या यत् असामञ्जस्यं तद् न सम्भवति। कुतः? दृष्टान्तभावात्, दृष्टान्तस्य भावात् वर्तमानत्वात्। एकस्यैव अवस्थान्वयेऽपि गुणदोषव्यवस्थितेः गुणस्य दोषस्य च व्यवस्थाविषये दृष्टान्तः वर्तते।
दृष्टान्तः वर्तते एकस्यैव अवस्थाद्वयान्वयेऽपि गुणदोषव्यवस्थितेः दृष्टान्तस्य विद्यमानत्वात् कथं तुशब्दोऽत्र हेयसम्बन्धस्य हेयसम्बन्धग्रन्थस्य असम्भाव्यतां द्योतयति इति। तत्र शरीरात्मभावः यतः भवति शरीरात्मभावः यतो भवति अतः हेयसम्बन्धगन्धः सम्भावयितुमेव न शक्यते। कथं प्रयोगः क्रियते पश्यतु। हेयसम्बन्धो नास्ति इति वक्तव्यम्। हेयसम्बन्धस्य गन्धः अयञ्च गन्धः नास्ति इति नोक्तः। अयञ्च सम्बन्धः हेयसम्बन्धगन्धः नास्ति इति नोक्तम्। गन्धः सम्भावितमेव न शक्यते इति उक्तम् तुशब्देन। एकस्यैव भगवतः अवस्थाद्वयेऽपि कारणावस्थायां कार्यावस्थायां च कारणावस्थायां तस्य दोषाः न भवन्ति। कार्यावस्थायां चेतनाचेतनयोः ब्रह्मापेक्षया अनतिरिक्तत्वात् चेतनाचेतनगताः दोषाः तत्र प्रसज्येरन् इति किल प्रश्नः। अवस्थाद्वयेऽपि तस्य दोषगन्धः नास्ति इति एतदुक्तं भवति इति। तत्र भगवान् चेतनाचेतन शरीरकः भगवान् यतः चेतनाचेतन शरीरकः अतः चेतनाचेतनयोः नियन्ता भवति। तस्य संकोच विकासात्मक अवस्थाद्वयं यदि भवति तदानीमपि दोषः नास्ति। संकोच विकासो सृष्टेः प्राक् भगवतः संकुचितत्व अवस्था सूक्ष्मावस्था इति उच्यते। सृष्टेः परं विकासावस्था संकोचः विकासश्च भगवतः कथं भवतः विशेषणद्वारा भवतः। चेतनाचेतन रूप शरीरगतौ संकोच विकासौ शरीरगतास्तु दोषाः नात्मनि प्रसज्यन्ते। तत्र गुणदोषव्यवस्थिते दृष्टान्तः वर्तते। कथम् आत्मगुणगताः गुणाः न शरीरे यथा देवमनुष्यादीनां सशरीराणां क्षेत्रज्ञानां तत्र पश्यन्तु शरीरे बालत्व इवत्व स्थविरत्वादयः दोषाः सन्ति। आत्मनि बालत्व इवत्वादयः दोषाः सन्ति। आत्मगताः ज्ञानसुखदुःखादयः शरीरे न सन्ति। गुणदोषव्यवस्थितिः वर्तते। किमर्थं गुणः उच्यते तद् न शङ्क्यते किल। शरीरस्य दोषाः शरीरिणी प्रसज्येरन् इति गुणदोषव्यवस्थितिः इत्युक्तौ तत्र गुणाः दोषाश्च व्यवस्थिततया सन्ति इति वक्तव्यं किल। व्यवस्था उच्यते चेत् एवं व्यवस्था अस्ति इति उच्यते चेत् तत्र शरीरगता दोषाः शरीरिणी न प्रसज्यन्ते इति वक्तुं शक्यते। तत् का अनुभूतिः का गुणाः कुतः उच्यन्ते इति वा तत्र तु तथा अनुभूतिर्नास्ति किल। स्पष्टता भवति किल। गुणानां दोषाणां च व्यवस्था उच्यते चेत् व्यवस्था नाम विभज्य तत्र अवस्थितेः प्रदर्शनं। तत्र अवस्थितेः गुणाः सन्ति दोषाः तेन तु स्पष्टता भवति। अपि च देवो जातः मनुष्यो जातः स एव बालः युवा स्थविरश्च इति व्यपदेशश्च मुख्यः। देवो जातः देवशरीरको जातः स एव बालः स एव युवा स एव स्थविरश्च इति प्रयोगश्च मुख्यः। यतः आत्मा एकः शरीरद्वारा स्थविरत्वादयः आत्मनि वर्तन्ते इति कृत्वा स एव बालः स एव स्थविरः इति वक्तुं शक्यते।
आत्मा यद्यपि नित्यः शरीरसम्बन्धस्य नूतनस्य संभवे देवो जातः मनुष्यो जातः इति आत्मनः जननं नास्ति शरीरद्वारा जननम् उच्यते तत्र पूर्वपक्षी उक्तवान् शरीरात्मभावः एव न सम्भवति चिदचिदात्मकस्य जगतः स्थूलस्य सूक्ष्मस्य च परमात्मानं प्रति शरीरभावः नोपपद्यते इत्युक्तम् तद्वदति अनाकलित सम्यन्यायानुगृहीत वेदान्तवाक्यगणस्य समुचि परिकल्पित कुतर्क विजम्बितम् इति अनाकलित सम्यन्याय अनुगृहीत वेदान्तवाक्यगणस्य सम्यन्याय अनुगृहीत वेदान्तवाक्यगणः अनाकलितः तेन सम्यन्यायकलापेन महता भारतेन च उपबृंहितवेदाय इत्यस्ति किल सम्यन्यायकलापो नाम बादरायणसूत्राणि तदेव उच्यते सम्यन्यायानुगृहीतवेदान्तवाक्यगणः येन अनाकलितः बादरायणसूत्राणि सम्यक् न पठितानि चत्वारि स्वमति परिकल्पितकुतर्क विजृम्भितम् इति स्वमति परिकल्पितकुतर्काः केचित् सन्ति विजृम्भितम् न सर्वे एव हि वेदान्ताः स्थूलस्य सूक्ष्मस्य चेतनस्य अचेतनस्य समस्तस्य परमात्मानं प्रति शरीरत्वं श्रावयन्ति यथा वाजसनेके काण्डशाखायां मार्जन्यशाखायां च अन्तर्यामि ब्राह्मणे यस्य पृथिवी शरीरम् इत्युक्तं यो विज्ञाने तिष्ठन् इत्युक्त्वा यस्य विज्ञानं शरीरम् इत्युक्तं काण्डशाखायां तथैव यात्मनि तिष्ठन् यस्य आत्मा शरीरम् इत्युक्तं तस्य परमात्मशरीरत्वम् अधीयते सुबालोपनिषदि यपृथिवीम् अन्तरे सञ्चरन् यस्य पृथिवी शरीरमित्यारभ्य चिदचितोः सर्वावस्थयोः परमात्मशरीरत्वम् उक्त्वा एष सर्वभूतान्तरात्मा अपहतपाप्मा दिव्यो देव एको नारायणः इति तत्र सर्वभूतानां परमात्मानं प्रति शरीरत्वं प्रतिपादितं वर्तते तत्र रामायणे जगत्सर्वं शरीरं ते इत्यस्ति यदम्बो वैष्णवः कायः ततो विप्र वसुन्धरा पद्माकारा समुद्भूता इति श्रीविष्णुपुराणे वर्तते तत्सर्वं वै हरेः सर्वो इति श्रीविष्णुपुराणे वर्तते तानि सर्वाणि तद्वपुः इत्यपि विष्णुपुराण श्लोकः सोऽभिध्याय शरीरात् स्वादिति मनुस्मृति तत्र स्वाद् भूतसूक्ष्मात् शरीरादिति अर्थवर्णनमपि कृतम् स्वाद् शरीरात् स्व अपृथक्सिद्धात् भूतसूक्ष्मात् एव सृष्टिं कृतवान् इति तत्र शरीरलक्षणे वक्तुं न शक्यते अतः शरीरात्मभावः उपादयितुं न शक्यते इति पूर्वपक्षिणा उक्तम् तत्र उच्यते शरीरशब्दः कुत्र प्रयुक्तः लोके कर्मफल सुखदुःख भोगसाधन इन्द्रियाश्रयः पञ्चवृत्तिप्राणाधीनधारणः पृथिव्यादिभूतसङ्घात विशेषः लोके वेदे च शरीरशब्देन उच्यते इति भवता उक्तम् तथा किमपि नास्ति तत्र अनुवृत्ताकारः कोऽपि नास्ति घटादिशब्दवत् एकाकारद्रव्यनियतवृत्तिम् अनासादितः एकाकारद्रव्ये नियतवृत्तिम् एकाकारद्रव्ये नियतवृत्तिम् अनासादितः वर्तते इदानीं घटशब्दः कम्बुग्रीवादिमत्वरूप एकाकारे एकाकारद्रव्ये नियमेन वृत्तिम् आसादितः तथा शरीरशब्दः नास्ति शरीरं तु भिन्नभिन्नं वर्तते अस्माकं शरीरम् एवं वर्तते अन्येषां प्राणिनां शरीरं भिन्नभिन्नं वर्तते कृमिकीटपतङ्गसर्प नर पशुप्रभृतिषु अत्यन्तविलक्षणाकारेषु द्रव्येषु अगौणप्रयुज्यमानः मुख्यतया प्रयुज्यते सर्पस्य शरीरम् इत्युच्यते अनन्तरम् अजस्य शरीरम् इत्युच्यते
गजस्य शरीरम् इत्युच्यते तत्र अस्माकं यादृशाकारः शरीरे तादृशाकारः तत्र तत्र नास्ति तथापि मुख्यतया शरीरशब्दः तत्र प्रयुज्यते तेन तस्य प्रवृत्तिनिमित्तव्यवस्थापनं सर्वप्रयोग आनुगुण्येन कार्यम् तदुक्तञ्च कर्मफलभोगहेतुः इत्यादि प्रवृत्तिनिमित्तलक्षणं सर्वप्रयोग अनुगुणं भवदुक्तलक्षणमस्ति किल सर्वप्रयोग अनुगुणं लक्षणं नास्ति ईश्वरशरीरतया वेदान्तादिषु अभिहितेषु पृथिव्यादिषु अव्याप्तेः तत्र तु इन्द्रियाश्रयत्वादिकं तु नास्ति किल पृथिव्यादौ ईश्वरस्य इच्छा विग्रहाः सन्ति रामकृष्णादि विग्रहाः एवं मुक्तानां स एकधा भवति त्रिधा भवति पञ्चधा इत्यादि विग्रहाः सन्ति किल तत्र कर्मफलभोगसाधन इन्द्रियाश्रयत्वमस्ति वा नास्ति तदेव कर्मफलभोगनिमित्तत्वाभावात् तेषां कर्मफलयोगनिमित्तत्वाभावात् तत्र योग इति पाठः वर्तते तत्र योग इत्युक्तावपि महान् दोषः नास्ति योग इत्युक्तावपि अनन्वितार्थकत्वं तु न भवति परन्तु भोग इत्येव परमपुरुष इच्छा विग्रहाश्च न पृथिव्यादि भूतसङ्घातविशेषाः परमात्मनः विग्रहः कः अप्राकृतविग्रहः पृथिव्यादिः भगवतः विग्रहः उभयत्रापि भूतसङ्घातविशेषत्वं नास्ति इयं पृथिवी भगवतः विग्रहः अथवा भगवतः विग्रहपदेन अप्राकृतविग्रहः स्वीक्रियन्ताम् तेषु न भूतसङ्घसंस्थानः देहः अस्य परमात्मनः इति स्मृतेः भूतसङ्घातविशेषत्वं नास्ति अतः भूतसङ्घातरूपत्वं शरीरस्य लक्षणमित्युक्तौ भगवतः अप्राकृतविग्रहेषु अव्याप्तम् पञ्चवृत्तिप्राणाधीनधारणत्वम् इत्युक्तं किल तदपि स्थावरशरीरेषु अव्याप्तम् स्थावरेषु प्राणः वर्तते परन्तु पञ्चधा अवस्थाय तत्र स्थितिः न स्वीक्रियते अप्राणिवत्सु स्वल्पासा स्थावरेषु ततोधिका इति तत्र स्थावरेषु हि प्राणसद्भावेपि तस्य प्राणस्य पञ्चधा अवस्थानं तु नास्ति पञ्चधा अवस्थाय शरीरस्य धारकत्वेन अवस्थानं नास्ति अहल्याशरीरे इन्द्रियाश्रयत्वं नास्ति कर्मनिमित्त शिलाकाष्ठादिशरीरे इन्द्रियाश्रयत्वं नास्ति सुखदुःखहेतुत्वं नास्ति अहल्याशरीरे पाषाणवय सुखदुःख हेतुभूत इन्द्रियाश्रयत्वं नास्ति इत्युच्यते कुतः इति चेत् इन्द्रियाणि तत्र न सन्ति सुखदुःखहेतुभूत इन्द्रियाश्रयत्वं नास्ति तत्र सुखदुःखहेतुत्वेन नास्ति इत्युच्यते भाष्यकारे कुतः इति चेत् पाषाणवद्भव इत्युक्तं किल तर्हि सुखदुःखादिकं नास्ति किल स्थितिः तत्र इदमेव परिहस्यते मन्ये काव्ये रघुवंशे तत्र सः गौतमः पाषाणकल्पं मोक्षम् इच्छति किल अतः पत्नीं पाषाणसदृशी भवेत् उक्तवान् तर्हि तु मोक्षं दत्तवान् किल तर्हि किं लक्षणं यस्य चेतनस्य यद्द्रव्यं सर्वात्मना स्वार्थेन यन्तुं धारयितुं च शक्यं तच्छेषतैकस्वरूपं च तत् तस्य शरीरमिति शरीरलक्षणम् अस्थेयम् द्रव्यत्वघटितम् उच्यते अत्र त्रीणि लक्षणानि
यस्य चेतनस्य यद्द्रव्यं स्वार्थे नियन्तुं शक्यं तत्तस्य शरीरं यस्य चेतनस्य यद्द्रव्यं सर्वात्मना स्वार्थे धारयितुं शक्यं तत्तस्य शरीरं यस्य चेतनस्य यद्द्रव्यं शेषतैकस्वरूपं तत्तस्य शरीरं सर्वस्यापि द्रव्यत्वस्य घटनं प्रथम लक्षणद्वये सर्वात्मना स्वार्थे इति पदद्वयं वर्तते शक्यम् इत्यपि वर्तते तस्य सर्वस्यापि जलप्रयोजनम् अत्रैव भगवता उक्तं वर्तते समन्वयः क्रियते इदानीम् अस्माकं शरीरं वर्तते यस्य चेतनस्य देवदत्तस्य चेतनस्य इत्यस्य चैतन्यविशिष्टस्य इत्यर्थः चैतन्यावच्छिन्न नियामकता निरूपित नियाम्यताश्रयत्व समानाधिकरण द्रव्यत्वम् इति वक्तव्यम् परन्तु सर्वात्मना स्वार्थे शक्यम् इति पदत्रयमस्ति तस्य पदत्रयस्य योगे तावत् इतोपि परिष्कारः अन्यथा भविष्यति पश्यामः यथाश्रुतभाष्यरीत्या समन्वयः प्रथमतः दृश्यते देवदत्तः कश्चित् चेतनः तस्य चेतनस्य यद्द्रव्यं तदीयं शरीरं सर्वात्मना स्वार्थे नियन्तुं स्वार्थे इत्यस्य स्वशक्ये इत्यर्थः स्वशक्ये नियन्तुं शक्यं सर्वात्मना इत्यस्य यावत् सत्तम् असम्बन्ध अनर्हम् यावत् सत्तम् यावत्पर्यन्तम् इदं शरीरं वर्तते तावत्पर्यन्तं सम्बन्धम् अविहाय असम्बन्ध अनर्हम् इत्यस्य सम्बन्धम् अविहाय इत्यर्थः अविहाय स्वार्थे स्वशक्ये नियन्तुं शक्यं तथैव धारयितुं शक्यम् इति समन्वयः ज्ञातः किल तत्र रुग्णशरीरे तावत् नियमनं तु नास्ति किल इति चेत् तत्र वस्तुतः नियमनशक्तिः वर्तते रोगेण प्रतिबन्धः जातः रोगेण नियमनशक्तिः प्रतिबन्धः वर्तते रोगेण नियमनशक्तिः तत्र प्रतिबन्धः वर्तते रुग्णशरीरादिषु नियमनादि अदर्शनं विद्यमानाया एव नियमनशक्तेः प्रतिबन्धकृतं विद्यमाना एव नियमनशक्तिः तस्याः प्रतिबन्धो जातः इति स्वार्थे इत्यस्य स्वविषये इत्यर्थवर्णनं कृतं मया तु स्वशक्ये इत्युक्तम् अर्थस्यात् विषये मोक्षे इति अभिधानविदः इति इदानीं रुग्णशरीरेषु व्यभिचारः नास्ति रुग्णशरीरे व्यभिचारवारणार्थं स्वशक्ये शक्यम् इत्युक्तं शक्तिः वर्तते तदानीमपि नियन्तुं शक्यत्वं वर्तते इति अग्न्यादेः शक्तिप्रतिबन्धात् औष्ण्यादि अदर्शनवत् अग्न्यादेः शक्तिप्रतिबन्धात् औष्ण्यादिकं न दृश्यते अग्न्यादेः शक्तिप्रतिबन्धात् यथा औष्ण्यादिकं न दृश्यते तद्वत् इति तर्हि प्रश्नः मृतशरीरमस्ति किल तस्य तु नियाम्यत्वं न दृश्यते किल इति चेत् मृतशरीरस्य भाष्यकारमते शरीरमेव नेष्यते यदा प्राणवियोगो जातः
चेतनवियोगो जातः तदानीमेव तस्य शरीरत्वं गतं तर्हि इदानीं दृश्यते किल चेत् पूर्वशरीरसदृशं किञ्चित् वस्तु तदानीं विशरितुम् आरब्धं वर्तते तर्हि तु लोके तस्य देवदत्तस्य इदं शरीरम् इति व्यवहारः वर्तते किल इति चेत् देवदत्तस्य यत् शरीरमासीत् तत्सदृशमिदं सेयं दीपज्वाला इतिवत् क्षणान्तरे च विशीर्यते पूर्वं शरीरतया परिक्लुप्त संघात एकदेशत्वेन च तत्र शरीरत्वं व्यवहारः ज्ञातं वा तत्र स्वशक्ये इत्यर्थे स्वविषये इत्यर्थे स्वार्थे इत्युक्तम् अन्यथा किं भवति विहङ्गमशरीरसाध्ये विहायो गमने अस्माकं शरीरस्य तत्र प्रवृत्तिः न भवति इति कृत्वा शरीरलक्षणस्य असम्भवो भवति तत्र असम्भवः भवति कथं यस्य चेतनस्य यद्द्रव्यं सर्वात्मना यावत् सत्तम् असम्बन्ध अनर्हम् यावद्द्रव्यभावित्वेन नियन्तुं शक्यम् इत्युक्तौ सर्वत्र नियन्तुं शक्यम् इति नास्ति किल अतः स्वशक्ये नियन्तुं शक्यम् तस्य शरीरस्य शक्यं किञ्चित् वर्तते तत्र नियन्तुं शक्यम् इत्यर्थः तत्र सर्वात्मना इति तावत् भृत्यादिवारणार्थं राज्ञः भृत्यः वर्तते सः किं भवति स्वशक्ये नियन्तुं शक्यः तर्हि राज्ञः भृत्यः शरीरमिति व्यवहारापति अतः सर्वात्मना इत्युक्तम् यावत् सत्तम् असम्बन्ध अनर्हम् भृत्यः स्वशक्ये नियन्तुं शक्यः नास्ति ज्ञातं वा तदर्थं सर्वात्मना इत्युक्तं द्रव्यमिति पदेन क्रियादीनां व्यावृत्तिः पूर्वमे उक्तमस्ति यस्य चेतनस्य इत्युक्तं किल चेतनस्य इति चैतन्यविशिष्टस्य इत्यर्थः अन्यथा धर्मभूतज्ञानस्य शरीरत्वावृत्तिः धर्मभूतज्ञानं द्रव्यं तस्य शरीरत्वावृत्तिः सर्वात्मना स्वार्थे नियन्तुं शक्यं धारयितुं शक्यं धर्मभूतज्ञानं स्वात्मानं प्रति स्वात्मानशरीरं स्यात् नियमनं नाम नियमं स्वकर्मद्वारा किल संकोचविकासो भवतः स्वाधीनं नास्ति कुतः स्वाधीनं स्वकर्मद्वारा किल भवति तथा किमपि नास्ति तस्य तु तज्ज्ञानं भवतु इति नास्ति तत् धर्मभूतज्ञानं चेत् धर्मभूतज्ञानस्य अन्यज्ञानद्वारा नियाम्यत्वं न भवति किल तथा किमपि सङ्कल्पः एव न भवति धर्मभूतज्ञानम् आत्मस्वरूपाधीन नियाम्यं वर्तते आत्मस्वरूपेण धार्यं वर्तते आत्मस्वरूपाधीन नियाम्यत्वाश्रयः भवति पुरुषतन्त्रं न इति तन्त्रत्वं कुतः न भवति पुरुषतन्त्रं न इति उच्यते प्रमाणतन्त्रं न पुरुषतन्त्रम् इति तद् नास्ति भोः तन्त्रं नाम तत् धर्मभूतज्ञानं तावत् तदधीनं भवति तावदेव आत्माधीनं भवति तावदेव आत्माधीनम् आत्मा नास्ति धर्मभूतज्ञानं कथं प्रवर्तते अतः चैतन्यविशिष्टस्य इत्युक्तम् चैतन्यावच्छिन्ननियामकतानिरुद्धनियाम्यत्वं चैतन्येन भवति चैतन्यं तावत् नियामकता अवच्छेदकम् चैतन्यावच्छिन्नाया नियामकता तन्निरूपितनियाम्यत्वं चैतन्येन भवति भूततत्त्वावच्छिन्न आधारतानिरूपित आधेयत्वं भूततत्त्वे भवति वा एतत् सर्वं तत्र अवयवग्रन्थे
निपुणः वर्तते सः जानाति तत्र अवयवग्रन्थे इदम् उक्तमस्ति स्वस्य स्वधर्मिदावच्छेद कर्तुं नास्ति इति उच्यते किल तद्वदेव अनन्तरं धारयितुम् इति विषये तथैव तच्छेषतैकस्वरूपञ्च इत्युक्तम् तच्छेषता एकस्वरूपमस्ति तत्र कोऽहं क्लेशः नास्ति शेषत्वं तावत् तन्निष्ठ अतिशय आधायकत्वम् इति एवं लक्षणत्रयम् उक्तं न्यायसिद्धान्तने एतत् लक्षणत्रये फलभूतं चतुर्थमपि लक्षणम् उक्तं सुलभतया यस्य चेतनस्य यद्द्रव्यम् अपृथक्सिद्धम् इत्युक्तम् अपृथक्सिद्धद्रव्यम् इत्येव उक्तमस्ति चैतन्यविशिष्टं प्रति अपृथक्सिद्धत्वं चैतन्यस्य नास्ति किल इति प्रकृते अशरीरं प्रकृते ईश्वर विषये समन्वयं करोति अतः सर्वं परमपुरुषेण सर्वात्मना स्वार्थे नियाम्यं धार्यं तच्छेषतैकस्वरूपमिति सर्वं चेतनाचेतनं तस्य शरीरम् अशरीरं शरीरेषु इत्यस्ति किल इति चेत् कर्मनिमित्तशरीरप्रतिषेधपरमिदं वाक्यम् यथोक्त सर्वशरीरत्वश्रवणात् उपरितन अधिकरणेषु च एतदुपपादयिष्यते उपरितन अधिकरणेषु च एतदुपपादयिष्यते शरीरत्वप्रयुक्तदोषाः अत्र भवेयुर्वा शरीरसम्बन्धप्रयुक्तदोषाः अत्र भवेयुर्वा इति चेत् भोक्त्रापत्त्यधिकरणे उभयलिङ्गाधिकरणे तत्र अयं प्रश्नः क्रियते समाधानमपि तत्र भविष्यति अपीतौ तद्वत्प्रसङ्गात् असमञ्जसं न तु दृष्टान्तभावादिति सूत्रद्वयम् प्रथमसूत्रं पूर्वपक्षसूत्रं द्वितीयसूत्रं सिद्धान्तसूत्रं तेन सूत्रद्वयेन इतरव्यपदेशादिति अधिगमसिद्धोऽर्थः स्मारितः इत्युच्यते इतरव्यपदेशात् चिताकरणादिदोषप्रसक्तिः इति पूर्वपक्षसूत्रं तस्य अधिकरणस्य इतरव्यपदेशाधिकरणं नाम सिद्धान्तसूत्रम् अधिकं तु भेदनिर्देशात् अस्मादिवच्च तदानुपत्तिः इति तत्र किम् उक्तम् इति चेत् इतरस्य इत्यस्य कोऽर्थः इतरस्य जीवस्य मया पूर्वे उक्तं सूत्रेषु इतरशब्दः जीवपरः इतरपरामर्शात् सहितेन इत्यत्र मया उक्तम् इतरशब्दः अत्रापि इतरव्यपदेशात् इतरस्य जीवस्य ब्रह्मभावव्यपदेशात् इत्यर्थः तर्हि जीवब्रह्मणो अभेदः चेत् हिताकरणादिदोषप्रसक्तिः ब्रह्मैव जीवः ब्रह्म चेत् कारणं जीवः सः स्वस्य हिताकरणं करोति वा जीव एव यदि कारणं तर्हि स्वस्य हित अकरणं करोति इति वक्तव्यमापद्यते इति पूर्वपक्षं कृत्वा अधिकं तु भेदनिर्देशादिति जीवापेक्षया ब्रह्म भिन्नम् अतिरिक्तम् इति समाहितमस्ति तत्र अधिकरणसिद्धः अर्थः यः सः अत्र स्मारितः न तु दृष्टान्तभावादित्यत्र स्मारितः तत्र तु किम् उक्तम् अस्ति दृश्यते तु इत्यनेन उभयोः ऐक्यं मत्वा प्रश्नः कृतः न तु दृष्टान्तभावादित्यत्र ऐक्यं नास्ति स्वरूपतः जीवब्रह्मणोः भेदः वर्तते इति समाहितम् अथवा न स्वपक्षदोषाच्च न केवलं ब्रह्मकारणवादस्य निर्दोषतया एतत् समाश्रयणं ब्रह्मकारणवादः निर्दोषः इति कृत्वा एतत् समाश्रयणं न स्वपक्षे प्रधानकारणत्वपक्षे दोषः अपि वर्तते इति कथं दोषः इति चेत् प्रधानकारणत्ववादे जगत्प्रवृत्तिः उपपादयितुं न शक्यते भवता जगत्प्रवृत्तिः कथम् उच्यते
पुरुषः स्वतः निर्विकारः चिन्मात्रैकरसः तस्य प्रकृति सन्निधानं यदा भवति तदानीं प्रकृतिधर्माध्यासः तत्र भवति। प्रकृतिसन्निधानं यदा भवति तदा प्रकृतिधर्माणां तत्र अध्यासः भवति। अनेन अध्यासेन जगत्प्रवृत्तिर्भवति। पुरुषे प्रकृतिधर्माः कर्तृत्वादयः यदा अध्यस्यन्ते तदानीं जगत्प्रवृत्तिर्भवति इति भवतां सिद्धान्तः। तत्र प्रश्नः भवतां मते चैतन्यस्वरूपः पुरुषः सः निर्विकारः तस्य प्रकृतिधर्माध्यासः भवति इति उच्यते किल। प्रकृतिधर्माध्यासो नाम प्रकृतिधर्माः तत्र अध्यस्यन्ते तत्र अध्यासहेतुभूतं प्रकृतिसन्निधानं किं रूपम्? सन्निधानं नाम किं? प्रकृतेः सद्भावः अथवा तद्गतः कश्चित् विकारः अतः उत पुरुषगतः कश्चित् विकारः। तृतीयपक्षः प्रथमतः खण्ड्यते। पुरुषगतः कश्चित् विकारः एव प्रकृतिसन्निधानम् इति वक्तुं न शक्यते। पुरुषगतः कश्चित् विकारः प्रकृतिसन्निधानम् इति वक्तुं न शक्यते। कुतः? पुरुषे विकारः नास्ति, सा अविक्रिया, सा सांख्यपुरुषः। प्रकृतेर्विकारः इति चेत् प्रकृतेर्विकारः महदादि प्रकृतेर्विकारः महदादि अध्यासनिबन्धनम् अध्यासेन भवति। तेन अध्यासः इति वक्तुं न शक्यते। अध्यासकार्यभूतः प्रकृतिविकारः अध्यासहेतुः कथं भवति? प्रथमपक्षः प्रकृतेः सन्निधानं नाम प्रकृतेः सद्भावः इति। तदानीं मुक्तस्यापि अध्यासः भवतु, तस्यापि प्रकृतिसन्निधानमस्ति किल। प्रकृतिसन्निधानमस्ति किल इति चेत् तत्पक्षे जगत्प्रवृत्तिर्नोपपद्यते। अयमर्थः अभ्युपगमेऽपि अर्थाभावात् इति रचनानुपत्त्यधिकरणे अन्ते वक्ष्यते। अभ्युपगमेऽपि अर्थाभावात् इति प्रयोजनं नास्ति। प्रकृतिकारणत्ववादः स्वीक्रियते चेदपि प्रयोजनं नास्ति। जगत्प्रवृत्तिः भवता उपादयितुं न शक्यते इति अग्रे वक्ष्यते। तर्काप्रतिष्ठानादपि भवता तर्कानुगृहीतः वेदान्तः इत्युक्तम्। स्मृतिः तर्कानुगृहीता सांख्यस्मृतिः इत्युक्तं किल। तर्कः अप्रतिष्ठितः भवति। तर्कस्य अप्रतिष्ठितत्वादपि श्रुतिमूलः ब्रह्मकारणतावादः एव स्वीकार्यः, प्रधानकारणतावादः न स्वीकार्यः। तर्कस्तावत् अप्रतिष्ठितः। तर्कस्य तु अवसानं न भवति। तर्कस्य अवसानं किमपि न भवति। शाक्यपक्षः, औलूक्यपक्षो नाम काणादपक्षः, अक्षपादपक्षः, न्यायपक्षः, कपिलपक्षः, पतञ्जलिपक्षः, तेषां तर्काणां परस्परं व्याघातः वर्तते। अतः तर्कस्य अप्रतिष्ठितत्वं गम्यते। तर्कः भौतिकतर्कः अप्रतिष्ठितो नाम अस्थिरः इति कथं ज्ञायते? परस्परं भवतां तत्र व्याघातेनैव ज्ञायते। अतः अप्रतिष्ठितः भवतां तर्कः इति। तैः तर्काप्रतिष्ठानादपि अन्यथामे चेत् एवमपि अन्यमोक्षप्रसङ्गः इति एकं सूत्रं कारितम् अद्वैतैः। तत् श्रुतप्रकाशिकायां खण्ड्यते। एकं सूत्रं न भवति, सूत्रशैलीविरोधः भवति। सूत्रकारः ईक्षतेर्नाशब्दं गौणश्चेर्नातृशब्दात् आनन्दमयोभ्यासात् विकारशब्दान्येन प्राचुर्यात् ज्ञेयत्वावचनाच्च इत्येव अत्र हेतोः अन्ते निवेशमेव सः इच्छति। परन्तु प्रश्नः व्यपदेशाच्च क्रियायां न चेत् निर्देशे पर्यायः इति एकं सूत्रमस्ति कर्तृधिकरणे, कर्ता शास्त्रार्थवत्वः इति। तत्र कथं व्यपदेशाच्च क्रियायां न चेत् निर्देश विपर्ययः इति उक्तमस्ति। व्यपदेशात् एकं सूत्रं भवतु इति चेत्
तत्र तु अवान्तरशङ्का जाता तन्निराकरणार्थं न चेत् निर्देशे पर्यायः इत्युक्तम्। अत्र तु तथा नास्ति इति लिखितमस्ति। उक्तहेतुदौस्त्यशङ्का परिहारपरत्वाभावात् उक्तहेतोः दुःस्थत्वशङ्का परिहारपरत्वं तत्र नास्ति। साध्याभावे अनिष्टप्रसञ्जनमुखेन हेतुदार्ढ्यपरो हि न चेदित्यादिकः सूत्रांशः। तत्र साध्याभावे अनिष्टप्रसञ्जनं यदि व्यपदेशाच्च क्रियायां विज्ञाने यज्ञं करोते इति वाक्योऽत्र उपात्तम्। यदि बुद्धेः कर्तृत्वम् उच्यते तर्हि विज्ञानेन इति किल भवेत्। अन्तःकरणं यदि अन्तःकरणस्य कर्तृत्वं यदि स्यात् तर्हि विज्ञाने यज्ञं करोते इति कथं भवति। विज्ञानेन इति किल भवितव्यम्। व्यपदेशाच्च क्रियायां कर्तृत्वेन व्यपदेशात् विज्ञाने यज्ञं करोते इति व्यपदेशात्। न चेत् यदि कर्तृत्वं तत्र कर्तृत्वम् आत्मनः नास्ति इत्युच्यते तर्हि विज्ञानशब्देन अन्तःकरणमेव यदि उच्येत तर्हि निर्देशविपर्ययः स्यात्। विज्ञानेन यज्ञं करोते इति स्यात् इति सूत्रार्थः। तत्र विज्ञानेन इति भवितव्यम् इति। तत्र अनिष्टप्रसञ्जनमुखेन हेतुदार्ढ्यपरः ग्रन्थः। अत्र तावत् हेतुन्तरमुच्यते। तत्र अनिष्टप्रसञ्जनपरत्वेन सूत्रशेषः उक्तः। अनिष्टप्रसञ्जनपरत्वेन सूत्रशेषः उक्तः। अतः पृथक् सूत्रत्वं नास्ति। अत्र तु अनिष्टप्रसञ्जनपरत्वं नास्ति, पृथक् हेतुः। इदानीं विद्यमानानां शाक्यादीनां तर्कान् उद्दुश्य अन्यथा प्रधानकारणवादम् अतिक्रान्त तदुपदर्शितदूषणत्वेन अनुमास्याम इति चेत् अन्यथा अनुमेयमिति चेत् भोः अस्माकं शाक्य औलौक्य आक्षेपादादि तर्काणां परस्परव्याहतिः अस्ति भवता उक्तम्। वयं साङ्ख्याः सर्वान् मतविशेषान् तदीयान् तर्कान् दूषयित्वा दूषणरहिततया तर्कान् वयं प्रयुज्महे इति चेत् तत्र उच्यते पुरुषबुद्धिमूलकाः एते तर्काः तेषाम् अवलम्बनमिति क्रियते। देशान्तरे कालान्तरे त्वदधिककुतर्ककुशलपुरुषः कश्चिदागच्छति। तदुत्प्रेक्षिततर्कदूष्यत्वं त्वदीयतर्कस्यापि सम्भावितमिति कृत्वा तर्काप्रतिष्ठानदोषात् अनिर्मोक्षात् दुर्वारः। तर्काप्रतिष्ठान एवमपि अनिर्मोक्षप्रसङ्गः। तर्काप्रतिष्ठानरूप दोषात् अनिर्मोक्षः दुर्वारः। अतः अतीन्द्रिये अर्थे शास्त्रमेव प्रमाणम्। शास्त्रमेव अनिर्मोक्षः नाम तस्मात् मोक्षः न भवति। अनिर्मोक्षः नाम दोषात् मुक्तिर्न भवति। दोषात् मुक्तिः न भवति। अतः अतीन्द्रिये अर्थे शास्त्रमेव प्रमाणम्। शास्त्रं नाम वेदः। तदुपब्रह्मणा एव तर्कः वक्तव्यः। भवदीयतर्कमनुसृत्य शास्त्रस्य अन्यथाकरणं न कर्तव्यम्। इदमेव सारम्। न विलक्षणत्वाधिकरणसारमिदमेव। त्वदीयतर्कमाश्रित्य शास्त्रस्य अन्यथाकरणं न कर्तव्यम्। शास्त्रानुसारि तर्कः प्रयोक्तव्यः। आश्रमं धर्मोपदेशं च वेदशास्त्राविरोधिना वेदाख्यशास्त्रं वेदशास्त्राविरोधिना यः तर्केण अनुसन्धत्ते वेद अविरोधिना तर्केण यः अनुसन्धत्ते सः धर्मं वेद नेतरः इति। अतः वेदविरोधित्वेन वेदार्थविशदीकरणरूपवेदोपब्रह्मणतर्क उपादानाय साङ्ख्यस्मृतिः नादरणीया। पङ्क्ति एवमस्ति किल। वेदविरोधित्वेन साङ्ख्यस्मृतिः नादरणीया। वेदविरोधित्वात् साङ्ख्यस्मृतिः किमर्थं नादरणीया। वेदार्थविशदीकरणरूपं यद् वेदोपब्रह्मणम् तादृशवेदोपब्रह्मणं रूपः यः तर्कः तादृशतर्क उपादानं यः इच्छति
तर्क उपादानाय सांख्यस्मृतिः नोपादेया यदा स्मृत्याग्रे तर्कः उक्तः इति अभिप्रायः पंक्ति एवं किल अन्वेति वेदविरोधित्वेन वेदार्थविशदीकरणरूप वेदोपब्रह्मण तर्क उपादानाय तर्क उपादानार्थं वेदोपब्रह्मणम् उपब्रह्मणरूपः तर्कः उपब्रह्मण तर्क अथवा उपब्रह्मणं विशदीकरणं तर्कश्च तयोः उपादानार्थं सांख्यस्मृतिः नादरणीया उपब्रह्मणकार तर्क उपादानार्थं तथा उच्यते चेदपि तर्कः सांख्यस्मृत्या तर्कः कथं सम्भवति उपादानाय नाम उपादानं येन क्रियते तेन वेदविरोधि सांख्यस्मृतिः नादरणीया इत्येव अर्थः सांख्यस्मृत्या तर्कः नोच्यते तर्क विशिष्टा सांख्यस्मृतिः किल दुस्तर्क अनुगुण सांख्यस्मृतिः तथैव उच्यते सांख्यस्मृत्या तर्कः नोच्यते